श्रीहरीशाय नमः वक्रतुं न महाकाय सूर्यकोटिस्समप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा गणनाथसरस्वती पञ्चयतानि स्मरे नित्यं वेदवानी प्रवर्तते विनायकं गुरुभानुम् ब्रह्मा विष्णुमहेश्वरं सरस्वतीं प्रणोम्याद्य सर्वकार्यार्थसिद्धये शान्ताकारं भुजगशयनं पद्मनाभो सुरेशं विश्वाधारं गगनसदृशं मेघवरनौ शुभाङ्गं लक्ष्मीकान्तनगमलैनै योगभिर्ध्यानगम्यं वन्दे विष्णुं भवभयकरम् सर्वलोकैकनाथं गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वर गुरुर्साक्षात्परब्रह्म तस्मै श्रीगुरवे नमः अश्वत्थमा बलिर्व्यासो हनुमांश्च विभीषणः कृपः परशुरामश्च सप्तते क्षीरजीवनः अहल्या द्रौपदी सीता राम मंदोदरी तथा पंचकन्या स्मरे नित्यम महापातकनाशनम अयोध्या मथुरा माया काशी कांजी गवंतिका पुरी द्वारावती चैव सप्तैत्या मोक्षदायिका ब्रह्म मुरारि त्रिपुरान्तकारी मनुष्य शिभूमि श्रूतो बुधश्च रुहश्च शुक्रश्च निराहू केतव पूर्वन्दु सर्वे ममसु प्रभादं बलर्व भीष्म भृल्लादो नारद ध्रवा षडैते वैष्णवस्थेशं स्मरणं पापनाशनं पुण्यश्लोकोन्नलो राजा पुण्यश्लोको युधिष्ठिरा पुण्यश्लोको विदेहश्च पुण्यश्लोको जनार्दन कराग्रे वसते लक्ष्मी कर्मध्ये सरस्वती करमूले तु गोविन्दः प्रभाते करदर्शनम् समुद्रवसने देवी पर्वतस्तनमण्डले विष्णुपत्ति नमस्तुभ्यं पादस्पर्शं क्षमस्व मे पादपर्शं क्षमस्व मे